श्री गुरुभ्यो नमः। हरिः ओम्। शुक्लाम्बरधरो विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ध्यानं पीताम्बरङ्गरविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपतान् गृहाश्रमी। गुरुर्गिराकाननमेत्य दृष्टवान् सुदृष्टशीलां कुलतामदाकुलां स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमम्। अधार्मकारे दशमी भवन् पुनः ददौ भवन्नाम युते सुते रतिम्। समृत्युकाले यमराज किङ्करान् भयङ्करान् स्त्रीन् अभिलक्ष्य यन्भिया पुरामनाक्त्वत्स्मृतवासना बलात् जुहावनारायण नामकं सुतम्। दुराश्रयस्यापि तदा त्वनिर्गत नामाक्षरमात्र वैभवात् पुरोभिपेतुर्भवदीय पार्षदाः चतुर्भुजाः पीतपता मनोरमाः। अमुञ्च सम्पाश्य विकर्षतो भतान् विमुञ्चते यारु रुधुर्बलाधमी। निवारितास्ते च भवज्जनैस्तदा निखिलन्यवेदयन्। भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृति किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे। श्रुतिस्मृतिभ्यां विहितावद्व्रतादयः पुनन्ति पापन्न लुनन्ति वासनाम्। अनन्तसेवा तु निकृन्तति द्वयीम् इति प्रभो त्वत्पुरुषा बभाषिरे। अनेन भो जन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीनाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे। नृणाम बुद्ध्यापि मुकुन्द कीर्तनं दहत्य गौघान् महिमास्य तादृशः यथाग्निरेधास्मि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे। इतीरितैर्याम्य भटैरपाश्रिते भवद्भटानां च गणेति रोहिते भवत्स्मृतिं काञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्कराद्वेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्ष दुच्छकैः सदेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतुपाख्यानं च
चित्तसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनौ व्यदित सगर्विवृदिक्कमाः आविर्बभूवित तदालसदष्टबाहुः तस्मै वरं ददिताञ्च वदोमसिग्नीं तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्रवासमृषये स मुमोच शापं भक्तोतमस्वृषिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः सृजत कुलौघान् दौहित्रसो सूनो रततस्य स विश्वरूपः त्वत्स्तोत्रवर्णितमजापयद् इन्द्रमाझौ देवत्वदीय महिमा खलु सर्वजैत्रः प्राक्षोरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरश प्रभावात् लब्ध्वैकपुत्रमत तत्र हते सपत्नी सङ्घैरमुह्यदव शस्तव माययासौ तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चन विदौ नृपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोत लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्व भजद्भवन्तम् तस्मै मृणाल धवलेन सहस्रशीर्ष्णा रूपेण भद्दनुतिसिद्धगणावृतेन प्रादुर्भवन्न चिरतोऽनुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधात त्वद्भक्तमौलिरतसोऽपि च लक्षलक्षम् वर्षाणि हर्षुलमना भुवनेषु कामं सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरूप्य गिरिमाप्य महत्स माजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिम् तं शङ्करं परिहसन्नु मयाभिषेपे निस्सम्भ्रमस्त्वयमयाचित शापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरपि भ्रममपास्य गतः पदन्ते त्वत्सेवनेन दितिरिन्द्रवधोद्यतापि तान् प्रात्युतेन्द्र सुहृदो मरुतो विलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमवमां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतूपाख्यानं च चेति त्रयोविंशतितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते।